अथाष्टमोऽध्यायः। सूत उवाच अथ ते सम्परेतानाम् स्वानामुदकमिच्छताम् दातुम् स कृष्णा गङ्गायाम् पुरस्कृत्य ययुस्त्रियः ते निनीयोदकम् सर्वे विलप्य च भृशम् पुनः आप्लुता हरिपादाब्ज रजः पूतसरिज्जले तत्रासीनम् कुरुपतिम् धृतराष्ट्रम् सहानुजम् गान्धारीम् पुत्रशोकार्ताम् पृथाम् कृष्णाम् च माधवः सान्त्वयामास मुनिभिः हतबन्धून् शुचार्पितान् भूतेषु कालस्य गतिम् दर्शयन्नप्रतिक्रियाम् साधयित्वा जातशत्रोः स्वम् राज्यम् कितवैर्हृतम् घातयित्वा सतो राज्ञः कचस्पर्शक्षतायुषः याजयित्वाश्वमेधैस्तम् त्रिभिरुत्तमकल्पकैः तद्यशः पावनम् दिक्षु शतमन्योरिवातनोत् आमन्त्र्य पाण्डुपुत्रांश्च शैनेयोद्धवसंयुतः द्वैपायनादिभिर्विप्रैः पूजितैः प्रतिपूजितः गन्तुम् कृतमतिर्ब्रह्मन् द्वारकाम् व्रतमास्थितः उपलेभेऽभिधावन्तीम् उत्तराम् भयविह्वलाम् उत्तर उवाच पाहि पाहि महायोगिन् देवदेव जगत्पते नान्यम् त्वदभयम् पश्ये यत्र मृत्युः परस्परम् अभिद्रवति मामीश शरस्तप्तायसो विभो कामम् दहतु माम् नाथ मामे गर्भो निपात्यताम् सूत उवाच उपधार्यवचस्तस्याः भगवान् भक्तवत्सलः अपाण्डवमिदम् कर्तुम् द्रौणेरस्त्रमबुध्यत तर्ह्येवाथ मुनिश्रेष्ठ पाण्डवाः पञ्चसायकान् आत्मनोऽभिमुखान् दीप्तान् नालक्ष्यास्त्राण्युपाददुः व्यसनम् वीक्ष्य तत्तेषाम् अनन्यविषयात्मनाम् सुदर्शनेन स्वास्त्रेण स्वानाम् रक्षाम् व्यदाद्विभुः अन्तस्तः सर्वभूतानाम् आत्मा योगेश्वरो हरिः स्वमायया वृणोद्गर्भम् वैराट्याः कुरुतन्तवे यद्यप्यस्त्रम् ब्रह्मशिरस्तु अमोघम् चाप्रतिक्रियम् वैष्णवम् तेजासाद्य समशाम्यद्भृगूद्वः मामंस्ताह्येतदाश्चर्यम् सर्वाश्चर्यमयेच्युते य इदम् मायया देव्या सृजत्यवतिहन्त्यजः ब्रह्मतेजो विनिर्मुक्तैः आत्मजैः सह कृष्णया प्रयाणाभिमुखम् कृष्णम् इदमाह पृथा सती कुन्त्युवाच नमस्ते पुरुषम् त्वाद्यम् ईश्वरम् प्रकृतेः परम् अलक्ष्यम् सर्वभूतानाम् अन्तर्बहिरवस्थितम् मायाजवनिकाच्छन्नम् अज्ञाधोक्षजमव्ययम् न लक्ष्यसे मूढदृशा नटो नाट्यधरो यता तथा परमहंसानाम् मुनीनाम् अमलात्मनाम् भक्तियोगविधानार्थम् कथम् पश्येम हि स्त्रियः कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्ग्रये यथा हृषीकेशकलेन देवकी कंसेन रुद्धाति चिरम् शुचार्पिता विमोचिताहम् च सहात्मजा विभो त्वयैव नाथेन मुहुर्विपद्गणात् विशान्महाग्नेः पुरुषाददर्शनात् असत्सभाया वनवासकृच्छ्रतः मृधे मृधेनेकमहारतास्त्रतो द्रौण्यस्त्रतश्चास्म हरेऽभिरक्षिताः विपदः सन्तु नः शश्वत् तत्र तत्र जगद्गुरो भवतो दर्शनम् यत्स्यात् अपुनर्भवदर्शनम् जन्मैश्वर्यश्रुतश्रीभिः
एधमानमदः पुमान् नैवार्हत्यभिदातुं वै त्वाम् अकिञ्चन गोचरम् नमो अकिञ्चन वित्ताय निवृत्तगुणवृत्तये आत्मा रामाय शान्ताय कैवल्यपतये नमः मन्ये त्वाम् कालमीशानम् अनादिनिधनम् विभुम् समम् चरन्तम् सर्वत्र भूतानाम् यन्मितः कलिः न वेद कश्चित् भगवंश्चिकीर्षितम् तवेहमानस्य नृणाम् विडम्बनम् न यस्य कश्चित् दयितोऽस्ति कर्हिचित् द्वेष्यश्च यस्मिन् विषमामतिर्नृणाम् जन्म कर्म च विश्वात्मन् अजस्या कर्तुरात्मनः तिर्यङ्घ्रिशिशु यादस्सु तदत्यन्तविडम्बनम् गोप्या ददे त्वयि कृतागसि दाम तावत् याते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् वक्त्रम् निनीय भयभावनया स्थितस्य सा माम् विमोहयति भीरपि यद्भिबेति केचिदाहुरजम् जातम् पुण्यश्लोकस्य कीर्तये यदोः प्रियस्यान्ववाये मलयस्येव चन्दनम् अपरे वसुदेवस्य देवक्याम् याचितोऽभ्यगात् अजस्त्वमस्य क्षेमाय वधाय च सुरद्विषाम् भारावतारणायान्ये भुवो नावैवो ददौ सीदन्त्या भूरिभारेण जातो ह्यात्मभुवार्तितः भवेस्मिन् क्लिश्यमानानाम् अविद्याकामकर्मभिः श्रवणस्मरणार्हाणि करिष्यन्निति केचन शृण्वन्ति गायन्ति गृह्णन्त्यभीक्ष्णशः स्मरन्ति नन्दन्ति तवेहितम् जनाः त एव पश्यन्त्यचिरेण तावकम् भवप्रवाहो परमम् पदाम्बुजम् अप्यद्यनस्त्वम् स्वकृते हितप्रभो जिहाससि स्वित्सुहृदोऽनुजीविनः येषाम् न चान्यद्भवतः पदाम्बुजात् परायणम् राजसु योजिताम् हसाम् केवयम् नाम रूपाभ्याम् यदुभिः सह पाण्डवाः भवतो अदर्शनम् यर्हि ऋषिकाणामिवेशितुः नेयम् शोभिष्यते तत्र यथेदानीम् गदाधरा त्वत्पदैरङ्किता भाति स्वलक्षणविलक्षितैः इमे जनपदा स्मृद्धाः सुपक्वौषधिवीरुदः वनाद्रिनद्युदन्वन्तो ह्येदन्ते तव वीक्षितैः अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमम् छिन्दि दृढम् पाण्डुषु वृष्णिषु त्वयि मे अनन्यविषया मतिः मधुपते सकृत रतिम् उद्वहता दद्धा गङ्गे वौगम् उदन्वति त्वयि मे अनन्यविषया मतिर्मधुपते सकृत रतिमुद्वहता दद्धा गङ्गे वौगम् उदन्वति श्रीकृष्ण कृष्ण सखा वृष्णिऋषभावनिदृग्राजन्यवंशदहनानपवर्गवीर्या गोविन्द गोद्विजसुरार्तिहरावतार योगेश्वराखिल गुरो भगवन्नमस्ते योगेश्वराखिल गुरो भगवन्नमस्ते योगेश्वराखिल गुरो भगवन्नमस्ते सूत उवाच पृतयेत्तम् कलपदैः परिणूताखिलोदयः मन्दम् जहास वैकुण्ठो मोहयन्निव मायया ताम् बाडमित्युपामन्त्र्य प्रविश्य गजसाह्वयम् स्त्रियश्च स्वपुरम् यास्यन् प्रेम्णा राज्ञा निवारितः व्यासाद्यैरीश्वरेहाज्ञैः कृष्णेनाद्भुतकर्मणा प्रबोधितोऽपीतिहासैः नाबुध्यत शुचार्पितः आह राजा धर्मसुतः चिन्तयन् सुहृदाम् वदम् प्राकृतेन आत्मना विप्राः स्नेहमोहवशम् गतः अहो मे पश्यता ज्ञानम् हृदि रूढम् दुरात्मनः
पारक्यस्यैव देहस्य बह्व्यो मे क्षौहिणीर्हताः बालद्विजसुहृन्मित्र पितृभ्रातृगुरुद्रुहः न मे स्यान्निरयान्मोक्षो ह्यपि वर्षायुतायुतैः नैनो राज्ञः प्रजाभर्तुः धर्मयुद्धे वदोद्विषाम् इति मे न तु बोधाय कल्पते शासनं वचः स्त्रीणाम् मद्धतबन्धूनाम् द्रोहो योऽसा विहोत्थितः कर्मभिर्गृहमेदीयैः नाहं कल्पो व्यपोहितुम् यथा पङ्केन पङ्काम्बः सुरया वा सुराकृतम् भूतहत्याम् तथैवैकाम् न यज्ञैर्मार्ष्टुमर्हति इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे अष्टमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणम् गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।